अखंड दीपाराधन श्री निर्गुण पारुका हो श्री गुरुदत्ता मम चित्ता श्रम शांत हो, श्री गुरुदत्ता मम चिता क्षमवियाता श्री श्री गुरु सर्वथा तू तो ही तकरारा तू आपत स्वजनम धाता सर्वथा तू तो सीता ता भय करता तू भय हता दंड बंडधरिता तू परिपाता तुजु बात मिना दुधी वार्ता तू आता आश्रयदाता शांत हो दंडा धर्षी था या मी गाऊणी गाथा तव चरणे नम माता तू तथापि दंडिसी देवा पूर्णा मग गृवा सोडविता तू सदा

चण्डिता हि आमी पापि पुनरपि सुखतथापि आवरि न च सन्तापि गच्छता स्खलनं क्वापि अस्य मानुनि न च हो कोऽपि निजकृपाले

सांभाळून मार्गावरता आणि ता विरुदा आणुनी चित्ता तू पावन दत्ता वळे आता आम्हावरता करुणा घ तू गुरुनाथा परिवार, दासामी हे घरदार, नवपदी अरपु असार संसाराहित आभार परिहरिषि करुणा सिंहो दीनानाथ सुबन्धो आम्हा अगलेशन न बाधो वासुदेव प्रार्थित श्रीपादश्रीवल्लभ त्वम् सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारिन्सुकीर्ते घोराकष्टाद्दुद्धरास्मान्नमस्ते नमस्ते त्वन्नो माता त्वम् पिताप्तोऽधिपस्त्वम् त्राता सद्गुरुस्त्वम् त्वाम् सर्वस्व प्रभो विश्वमूर्ते घोराकष्टा उद्धरास्मान् नमस्ते पापम् तापम् व्याधिमाधिम् च दैन्यम् भीतिम् क्लेशम् त्वम् ्रातारन्नो वीषयीशास्तजूर्ते घोराकष्टा दुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वम् शरण्योऽकहर्ता कुर्वा त्रेयानुग्रहम् पूर्णराते घोरात् कष्टाद्भरास्मान्नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभक्तिम् सत्सङ्गाप्तिम् देहि भुक्तिम् च मुक्तिम् भावासक्तिम् चाखिलानन्दमूर्ते घोरात् कष्टाद्भरास्मान्नमस्ते श्लोक पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेन्नियतो भक्त्या स श्रीधत्त भवेत्